नमः इंद्रियाय च गत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवे च मयोभवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः चीत्याय च कूल्याय च नमः पार्याय च वार्याय च प्रकरणाय च उत्तारणाय च नमः आचार्याय च दात्याय च नमः सत्याय च पेन्याय च नमः शिवत्याय च प्रभात्याय च नमः हिरण्याय च प्रभत्याय च नमः पिगंसराय च शयनाय च नमः कबर्जिने च पुरस्त्रिये च नमः गोष्ठ्याय च गृह्याय च नमः सल्जाय च लेख्याय च नमः काट्याय च तत्परेष्ठाय च नमः सज्जाय च नमः भागं सज्जाय च रजस्याय च नमः शुक्याय च हरियाय च नमः लोभ्याय च लभ्याय च नमः ऊर्म्याय च शूर्म्याय च नमः पन्याय च पन्नसत्याय च नमः बहनुमानाय च अक्किदरे च प्रक्किदरे च नमो वक्रिकेभ्यो देवानागं हृदयेभ्यः विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांधकाय त्रिकालाग्नि रुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। कर्पूराणि दर्शयामि अनन्तरमात्मनि समर्पयामि कर्पूरोत्तम आचार्य जपे का आवाजम पूर्ण यज्ञ कर्पूर जगत ओम दानाम जहार शुक्रम वीरबौरी नान्यपन्थ अजनाय विद्यते प्रजापाहं पुष्पान् भवति चन्द्रबाबां पुष्पं प्रजापाहं पुष्पान् भवति हैदनं वेद हैदनवां भवति एवं वेदा
तं गुहायां विभ्राजते तत्त्वयो विशन्ति वेदान्तविद्यां संयुक्तार्था संज्ञाति लोकात्रयशस्त्रसत्त्वाः ते ब्रह्मलोके पुरान्तकाले कराम्यापरिमुच्यन्ते सर्वे तत्रं विदां कर्मेण तदुतं विस्मृतैकं तत्रापि दक्षिणं भगनं विशोकस्तस्मिन् निजस्तुभादिजति यो वेदादोत्तरप्रोक्तो वेदान्ते च प्रयुक्तः तस्य प्रमेयस्य परस्य महेश्वरः देवताभ्यः नमः वेदोक्त मन्त्रपुष्प अञ्जलिं समर्पयामि पुष्पतमुन्नत्यर्थास्मृतिहानिकानि च पापानि जन्मान्तर तानि नश्यन्ति पदे पदे गजानन कर्णार्कं गजाननम् अकर्निशम् अनेकदं तद्भक्तानाम् एकदन्तं नमास्महे आदित्याय च सोमाय मंगलाय बुधाय च शुक्र आदित्यस्य राहवे केतवे नमः मृत्युंजयाय रुद्राय नीलकण्ठाय संभवे अमृतेशाय सर्वाय महादेवाय ते नमः महादेवं महेशानं महेश्वर उमापतिं महासेन ओं वन्दे महाभय निवारणं अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरः